श्रीव्यासकृतं पितृस्तोत्रम् जाबालिरुवाच। गुरून्वद महाभाग वेदव्यासजगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धशित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते। यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच। ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। जाबालिरुवाच। गुरून्वद महाभाग वेदव्यासजगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां
तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं
जपादिविफलं तत्र दग्धशित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च
सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः
यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धशित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदति। यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं
सर्वकर्माण्यथार्हते। जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धशित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते। यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हते। जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः।
एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धशित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते। यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र
दग्धशित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय
सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति जाबालिरुवाच गुरून्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तो कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि अस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात्
कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यम् तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। श्रीव्यासमुनिकृतं पितृस्तोत्रम् श्रीपितृदेवार्पणमस्तु।